श्रीगणेशाय नमः। अथ श्रीयमस्तोत्रम्। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः। प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कार्यता चैव भूतभव्य भवत्प्रभो। पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो। कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा। हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः। एकदृग्बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते। क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः। क्वचित् बालः क्वचित् वृद्धा क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शाश्वता धर्महेतुना। प्रत्यक्षं दृश्यते देवः त्वद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः। जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते। रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः। पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः। नत्वा सक्ता स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मव्रताम्बरः। कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री यमदेवार्पणमस्तु। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः। प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कार्यता चैव भूतभव्य भवत्प्रभो। पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो। कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा। हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः। एकदृग्बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते।
क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शाश्वता धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सक्ता स्थानात् पातनाय कदाचन तस्मात् त्वं सर्वदेवेषु एको धर्मव्रताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः श्री यमदेवार्पणमस्तु त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते कर्ता कार्यता चैव भूतभव्य भवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्डसदृश श्रीमान् मार्तण्डस्वतेजसा हव्यकव्यवहात्महि प्रभविष्णो नमोऽस्तु ते पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शाश्वता धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सक्ता स्थानात् पातनाय कदाचन तस्मात् त्वं सर्वदेवेषु एको धर्मव्रताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः श्री यमदेवार्पणमस्तु त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते
कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कार्यता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणे विरूपाक्ष पार्श्वहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रति श्राद्धि नित्ययुक्तो महातपा एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते। क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धा क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शासता धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते। रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सक्ता स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मव्रताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री यमदेवार्पणमस्तु। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कार्यता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणे विरूपाक्ष पार्श्वहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रति श्राद्धि नित्ययुक्तो महातपा एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते। क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धा क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शासता धर्महेतुना
प्रत्यक्षं दृश्यते देव तद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते। रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सक्ता स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मव्रतांवरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री यमदेवार्पणमस्तु। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कार्यता चैव भूतभव्य भवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणे विरूपाक्ष पार्श्वहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः एकदृग्बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते। क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धा क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शासता धर्महेतुना। प्रत्यक्षं दृश्यते देव तद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते। रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सक्ता स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मव्रतांवरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री यमदेवार्पणमस्तु। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कार्यता चैव भूतभव्य भवत्प्रभो पावको मोहनश्चैव
संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पार्श्वहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्डसदृश श्रीमान् मार्तण्डस्वतेजसा हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते पापहन्ताव्रति श्राद्धि नित्ययुक्तो महातपाः एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शासता धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सक्ता स्थानात् पातनाय कदाचन तस्मात् त्वं सर्वदेवेषु एको धर्मव्रताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः श्री यमदेवार्पणमस्तु त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते कर्ता कार्यता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पार्श्वहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्डसदृश श्रीमान् मार्तण्डस्वतेजसा हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते पापहन्ताव्रति श्राद्धि नित्ययुक्तो महातपाः एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शासता धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते रसियो वा तथा क्रुद्धा
हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सत्ता स्थानात् पातनाय कदाचन तस्मात् सर्वदेवेषु एको धर्मव्रताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री यमदेवार्पणमस्तु। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कार्यता चैव भूतभव्य भवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवहात्वमहि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते। क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शासता धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते। रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सत्ता स्थानात् पातनाय कदाचन तस्मात् सर्वदेवेषु एको धर्मव्रताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री यमदेवार्पणमस्तु। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कार्यता चैव भूतभव्य भवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते।
मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपा एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शासता धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सक्ता स्थानात् पातनाय कदाचन तस्मात् त्वं सर्वदेवेषु एको धर्मव्रताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः श्री यमदेवार्पणमस्तु त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते कर्ता कार्यता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव सञ्चेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पार्श्वहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवहात्वमिहि प्रभविष्णो नमोऽस्तु ते पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपा एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचित् दण्डी क्वचित् मुण्डी क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शासता धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं त्वत्तः चान्यो न दृश्यते रसियो वा तथा क्रुद्धा हतबन्धुसहज्जनाः पतिव्रतास्तु या नार्यो दुःखिताः तपसि स्थिताः नत्वा सक्ता स्थानात् पातनाय कदाचन तस्मात् त्वं सर्वदेवेषु एको धर्मव्रताम्बरः
कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री यमदेवार्पणमस्तु।